ॐ नारायण अखिलगुरो भगवन्नमस्ते। नमस्ते। दशकं 14 कपिल अवतारः। समनुस्मृततावकाङ्घ्रियुग्मः। समनुस्मृततावगाङ्घ्रियुग्मः। समनुस्पङ्कजसम्भवाङ्गजन्मा। समनुस्पङ्कजसम्भवाङ्गजन्मा। समनुस्मृततावकाङ्घ्रियुग्मः। समनुस्मृततावगाङ्घ्रियुग्मः। समनुः पङ्कजसम्भवाङ्गजन्मा। समनुः पङ्कजसम्भवाङ्गजन्मा। निजमन्तरमन्तरायहीनम्। निजमन्तरमन्तरायहीनम्। चरितं ते कथयन् सुखं निनाय। चरितं ते कथयन् सुखं निनाय। निजमन्तरमन्तरायहीनम्। निजमन्तरमन्तरायहीनम्। चरितं ते कथयन् सुखं निनाय। चरितं ते कथयन् सुखं निनाय। समनुस्मृततावकाङ्घ्रियुग्मः। समनुः पङ्कजसम्भवाङ्गजन्मा। समनुस्मृततावगाङ्घ्रियुग्मः। समनुस्पङ्कजसम्भवाङ्गजन्मा। निजमन्तरमन्तरायहीनम्। चरितं ते कथयन् सुखं निनाय। निजमन्तरमन्तरायहीनम्। चरितं ते कथयन् सुखं निनाय। समनुस्मृततावकाङ्घ्रियुग्मः। समनुः पङ्कजसम्भवाङ्गजन्मा। निजमन्तरमन्तरायहीनम्। चरितं ते कथयन् सुखं निनाय। समये खलु तत्र कर्दमाख्यो। समये खलु तत्र कर्दमाख्यो। द्रुहिणश्चाय भवस्तदीयवाचा। द्रुहिणश्चाय भवस्तदीय वाचा। समये खलु तत्र कर्दमाख्यो। समये खलु तत्र कर्दमाख्यो। द्रुहिणश्चाय भवस्तदीयवाचा। द्रुहिणश्चाय भवस्तदीयवाचा। धृतसर्गरसो निसर्गरम्यम्। धृतसर्गरसो निसर्गरम्यम्। भगवस्त्वामयुतं समाग्निषेवे। भगवस्त्वामयुतं समाग्निषेवे। धृतसर्गरसो निसर्गरम्यम्। धृतसर्गरसो निसर्गरम्यम्। भगवंस्त्वामयुतं समाग्निषेवे। भगवंस्त्वामयुतं समानिषेवे। समये खलु तत्र कर्दमाख्यो। द्रुहिणश्चाय भवस्तदीयवाचा। समये खलु तत्र कर्दमाख्यो। द्रुहिणश्चाय भवस्तदीय वाचा। धृतसर्गरसो निसर्गरम्यम्। भगवंस्त्वामयुतं समाग्निषेवे। धृतसर्गरसो निसर्गरम्यम्। भगवंस्त्वामयुतं समानिषेवे। समये खलु तत्र कर्दमाख्यो। द्रुहिणश्चाय भवस्तदीयवाचा। धृतसर्गरसो निसर्गरम्यम्। भगवंस्त्वामयुतं समाग्निषेवे। गरुडोपरि कालमेघकम्रम्। गरुडोपरि कालमेघकम्रम्। विलसत्केलिसरोजपाणिपद्मम्। विलसत्केलिसरोजपाणिपद्मम्। गरुडोपरि कालमेघकम्रम्। गरुडोपरि कालमेककम्रम्। विलसत्केलिसरोजपाणिपद्मम्। विलसत्केलिसरोजपाणिपद्मम्। हसितोल्लसिताननं विभो त्वम्। हसितोल्लसिताननं विभो त्वम्। वपुराविष्कुरुषे स्म कर्दमाय। वपुराविष्कुरुषे स्म कर्दमाय। हसितोल्लसिताननं विभो त्वम्। हसितोल्लसिताननं विभो त्वम्। वपुराविष्कुरुषे स्म कर्दमाय। वपुराविष्कुरुषे स्म गर्दमाय। गरुडोपरि कालमेघकम्रम्। विलसत्केलिसरोजपाणिपद्मम्। गरुडोपरि कालमेघकम्रम्। विलसत्केलिसरोजपाणिपद्मम्। हसितोल्लसिताननं विभो त्वम्। वपुराविष्कुरुषे स्म कर्दमाय। हसितोल्लसिताननं विभो त्वम्। वपुराविष्कुरुषे स्म गर्दमाय। गरुडोपरि कालमेघकम्रम्। विलसत्केलिसरोजपाणिपद्मम्। हसितोल्लसिताननं विभो त्वम्। वपुराविष्कुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै। स्तुवते पुलकावृताय तस्मै। मनुपुत्रीं दयिनां न वापि पुत्रीः। मनुपुत्रीं दयिनां न वापि पुत्रीः। स्तुवते पुलकावृताय तस्मै। स्तुवते पुलकावृताय तस्मै। मनुपुत्रीं दयिनां न वापि पुत्रीः। मनुपुत्रीं दयिनां न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात्। कपिलं च सुतं स्वमेव पश्चात्। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। कपिलं च सुतं स्वमेव पश्चात्। कपिलं च सुतं स्वमेव पश्चात्। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। स्तुवते पुलकावृताय तस्मै। मनुपुत्रीं दयिनां न वापि पुत्रीः। स्तुवते पुलकावृताय तस्मै। मनुपुत्रीं दयिनां न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात्। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। कपिलं च सुतं स्वमेव पश्चात्। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। स्तुवते पुलकावृताय तस्मै। मनुपुत्रीं दयिनां न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात्। स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुष्यतरूपया महिष्या। समनुष्यतरूपया महिष्या। गुणवत्या सुतया च देवहूत्या। गुणवत्या सुतया च देवहूत्या। समनुष्यतरूपया महिष्या। तमनुशतरूपया महिष्या। गुणवत्या सुतया च देवहूत्या। गुणवत्या सुतया च देवहूत्या। भवदीरिति नारदोपदिष्टः। भवदीरित नारदोपदिष्टः। समगात् कर्दममागति प्रतीक्षम्। समगात् कर्दममागति प्रतीक्षम्। भवदीरित नारदोपदिष्टः। भवदीरित नारदोपदिष्टः। समगात् कर्दममागति प्रतीक्षम्। समगात् कर्दममागति प्रतीक्षम्। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या। भवदीरिति नारदोपदिष्टः। समगात् कर्दममागति प्रतीक्षम्। भवदीरित नारदोपदिष्टः। समगात् कर्दममागति प्रतीक्षम्। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या। भवदीरिति नारदोपदिष्टः। समगात् कर्दममागति प्रतीक्षम्। मनुनोपहृतां च देवहूतिम्। मनुनोपहृतां च देवहूतिम्। तरुणीरत्नमवाप्य कर्दमोऽसौ। तरुणीरत्नमवाप्य कर्दमोऽसौ। मनुनोपहृतां च देवहूतिम्। मनुनोपहृतां च देवहूतिम्। तरुणीरत्नमवाप्य कर्दमोऽसौ। तरुणीरत्नमवाप्य कर्दमोऽसौ। भवदर्चननिर्वृतोऽपि तस्याम्। भवदर्चननिर्वृतोऽपि तस्याम्। दृढशुश्रूषणया दधौ प्रसादम्। दृढशुश्रूषणया ददौ प्रसादम्। भवदर्चननिर्वृतोऽपि तस्याम्। भवदर्चननिर्वृतोऽपि तस्याम्। दृढशुश्रूषणया ददौ प्रसादम्। दृढशुश्रूषणया ददौ प्रसादम्। मनुनोपहृतां च देवहूतिम्। तरुणीरत्नमवाप्य कर्दमोऽसौ। मनुनोपहृतां च देवहूतिम्। तरुणीरत्नमवाप्य कर्दमोऽसौ। भवदर्चननिर्वृतोऽपि तस्यां। दृढशुश्रूषणया ददौ प्रसादम्। भवदर्चननिर्वृतोऽपि तस्यां। दृढशुश्रूषणया ददौ प्रसादम्। मनुनोपहृतां च देवहूतिम्। तरुणीरत्नमवाप्य कर्दमोऽसौ। भवदर्चननिर्वृतोऽपि तस्यां। दृढशुश्रूषणया ददौ प्रसादम्। स पुनस्त्वदुपासनप्रभावात्। स पुनस्त्वदुपासनाप्रभावात्। दयिता कामकृते कृते विमाने। दयिता कामकृते कृते विमाने। स पुनस्त्वदुपासनप्रभावात्। स पुनस्त्वदुपासनप्रभावात्। दयिता कामकृते कृते विमाने। दयिता कामकृते कृते विमाने। वनिताकुलसङ्कुलो नवात्मा। वनिताकुलसङ्कुलो नवात्मा। व्यहरद्धेव पथेषु देवहूत्या। व्यहरद्देवपदेषु देवहूत्या। वनिताकुलसङ्कुलो नवात्मा। वनिताकुलसङ्कुलो नवात्मा। व्यहरद्देव पथेषु देवहूत्या। व्यहरद्देव पदेषु देवहूत्या। स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने। स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने। वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या। वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पदेषु देवहूत्या। स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने। वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या। शतवर्षमथ व्यतीत्य सोऽयम्। शतवर्षमथ व्यतीत्य सोऽयम्। नवकन्या समवाप्य धन्यरूपाः। नवकन्या समवाप्य धन्यरूपा। शतवर्षमथ व्यतीत्य सोऽयम्। शतवर्षमथ व्यतीत्य सोऽयम्। नवकन्या समवाप्य धन्यरूपाः। नवकन्या समवाप्य धन्यरूपाः। वनमानसबुद्ध्यतोऽपि कान्ता। वनमानसबुद्ध्यतोऽपि कान्ता। हितकृत्वज्जनतोत्सुको न्यवात्सीत्। कृतकृत्वज्जननो सुको न्यवात्सीत्। वनमानसबुद्ध्यतोऽपि कान्ता। वनमानसबुद्ध्यतोऽपि कान्ता। हितकृद्वज्जननोत्सुको न्यवात्सीत्। हितकृत्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः। शतवर्षमथ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः। वनमानसबुद्ध्यतोऽपि कान्ता हितकृद्वज्जननोत्सुको न्यवात्सीत्। वनमानसबुद्ध्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः। वनमानसबुद्ध्यतोऽपि कान्ता हितकृद्वज्जननोत्सुको न्यवात्सीत्। निजभर्तृगिरा भवन्निषेवा। निजभर्तृगिरा भवन्निषेवा। निरतायामथ देवदेवहूत्याम्। निरतायामथ देवदेवहूत्याम्। निजभर्तृगिरा भवन्निषेवा। निजभर्तृगिरा भवन्निषेवा। निरतायामथ देवदेवहूत्याम्। निरतायामथ देवदेवहूत्याम्। कपिलस्त्वमजायथा जनानाम्। कपिलस्त्वमजायथा जनानाम्। प्रतयिष्यन् परमात्मतत्त्वविद्याम्। प्रतयिष्यन् परमात्मतत्त्वविद्याम्। कपिलस्त्वमजायथा जनानाम्। कपिलस्त्वमजायथा जनानाम्। प्रथयिष्यन् परमात्मतत्त्वविद्याम्। प्रथयिष्यन् परमात्मतत्त्वविद्याम्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम्। निजभर्तृगिरा भवन्निषेवा निरतायामद देवदेवहूत्याम्। कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम्। कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने। वनमेयुषि कर्दमे प्रसन्ने। मतसर्वस्वमुपादिशन् जनन्यै। मतसर्वस्वमुपादिशन् जनन्यै। वनमेयुषि कर्दमे प्रसन्ने। वनमेयुषि कर्दमे प्रसन्ने। मतसर्वस्वमुपादिशन् जनन्यै। मतसर्वस्वमुपादिशन् जनन्यै। कपिलात्मकवायुमन्दिरेश। कपिलात्मकवायुमन्दिरेश। त्वरितं त्वं परिपाहि मां गदौघात्। त्वरितं त्वां परिपाहि मां गदौघात्। कपिलात्मकवायुमन्दिरेश। कपिलात्मकवायुमन्दिरेश। त्वरितं त्वं परिपाहि मां गदौघात्। त्वरितं त्वं परिपाहि मां गदौघात्। वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्यै। वनमेयुषि कर्दमे प्रसन्ने मदसर्वस्वमुपादिशन् जनन्यै। कपिलात्मकवायुमन्दिरेश। त्वरितं त्वं परिपाहि मां गदौघात्। कपिलात्मकवायुमन्दिरेश। त्वरितं त्वं परिपाहि मां गदौघात्। वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्यै। कपिलात्मकवायुमन्दिरेश। त्वरितं त्वं परिपाहि मां गदौघात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्री गुरुवायूरप्पा चरणं। नारायण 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 नारायण।